वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहम् अद्य हकारस्य द्विरुपदेशः रेफोपदेशस्थानि विचारश्च इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः हयवरट् सूत्रमस्ति, हल् सूत्रमस्ति। हयवरट् सूत्रे हकारः पठितः, हल् सूत्रे च हकारः पठितः। द्विवारं हकारोपदेशस्य किं प्रयोजनम् इति विचारः। द्वितीयः अंशः, यदि हकारः पूर्वत्र नास्ति, हल् सूत्रे एव स्यात्, तर्हि अट्ग्रहणे हश् ग्रहणे च हकारग्रहणं कर्तव्यम् इति विचारः द्वितीयः अंशः। यदि हकारः पूर्वत्रैव स्यात्, अर्थात् हयवरट् सूत्रे एव स्यात्, तर्हि कित्व स इड्विधयः जल् ग्रहणानि च इति वार्तिकमस्ति। तस्य वार्तिकस्य व्याख्यानम्, अर्थात् कित्वविधौ, सविधौ, इड्विधौ जल् घटितसूत्रेषु च हकारग्रहणं कर्तव्यम् इति विचारः तत्र प्रस्तूयते। तदनन्तरं तस्मात् पूर्वोपदेशः परोपदेशश्च हयवरट् सूत्रे एवं हल् सूत्रे च हकारग्रहणं कर्तव्यम् इति सिद्धान्तः। तदनन्तरं हयवरट् सूत्रे रेफः हरयवट् इति पूर्वत्र उपदेष्टव्यं वा, हयवरट् इति परत्र उपदेष्टव्यं वा इति विचारः क्रियते। यदि पूर्वत्र चेत् को वा दोषः, किं प्रयोजनं? यदि परोपदेशः चेत् को वा दोषः, किं प्रयोजनम् इति एते अंशाः मुख्यतया अस्मिन् पाठ्यांशे प्रस्तूयन्ते। उपोद्घातः। हयवरट् सूत्रे हल् सूत्रे च हकारः द्विवारम् उपदिष्टः। कुतः? तस्य प्रयोजनं किम् इति आलोचनीयम्। हयवरट् सूत्रे मास्तु, हल् सूत्रे एव हकारः भवतु इत्युक्तौ अट् हश् ग्रहणेषु हकारोपदेशः हकारग्रहणं कर्तव्यम् इत्युक्तम्। अट् हश् ग्रहणेषु यत्र अट् घटित सूत्राणि वर्तन्ते, हश् घटित सूत्राणि वर्तन्ते, तत्र हकारग्रहणं कर्तव्यम्। नाम दीर्घादटि नित्यम् अट् कुप्वाङ् व्यवायेपि इत्यादीनि सूत्राणि सन्ति किल, तत्र हकारग्रहणं कर्तव्यम्। कुतः? यदि हकारः अट् प्रत्याहारे नास्ति, तर्हि नाम परोपदेशे अट् प्रत्याहारे नास्ति, इदानीं परोपदेशे परत्र उपदिष्टः, तदानीं हकारस्य अट् प्रत्याहार अनन्तर्गतत्वेन तत्प्रयुक्तं कार्यं न भवेत्। अतः अट् प्रत्याहारे अट् घटित सूत्रे हकारग्रहणं कर्तव्यम्। एवमेव परत्र उपदेशे, नाम पूर्वत्र उपदेशाभावे हश् घटित सूत्राणि सन्ति। हश् च तत्र हश् प्रत्याहार अन्तर्गतः न भवति हकारः, तत्रापि हकारग्रहणं कर्तव्यम्। एवमेव इट् प्रत्याहारः विभाषेटः, तत्रापि हकारग्रहणं कर्तव्यम् इति।
तस्मिन् पक्षे यदि परोपदेशे पूर्वत्र हकारस्य यदि उपदेशः न स्यात् तर्हि एवं कार्यम् इत्युक्तम्। यदि हकारः पूर्वत्रैव उपदिश्येत नाम हयवरट् सूत्रे एव हकारः वर्तते, हल् सूत्रे हकारः नास्ति, तर्हि कुत्र हकारग्रहणं कर्तव्यम् इत्युक्तौ कित्वा स इड्विधयः झल् ग्रहणानि च इति वार्तिकमस्ति। कित्वा स इड्विधयः कित्वत्सेड्विधयः झल् ग्रहणानि एतावन्मात्रमस्ति। अर्थात् कित्वविधौ, कित्वं नाम रलो व्युपधाद्धलादेः संश्च इति सूत्रम्, तत्र हकारग्रहणं कर्तव्यम्। एवं सविधौ शल युगोपधादनिटत् सः तस्मिन् सूत्रे हकारग्रहणं कर्तव्यम्। इड्विधौ रुदादिभ्यः सार्वधातुके तत्रापि हग्रहणं कर्तव्यम्। एवमेव झल् ग्रहणं नाम झल् घटितं यत् सूत्रं वर्तते अथवा यानि सूत्राणि वर्तन्ते तत्रापि हकारग्रहणं कर्तव्यम् इति। एवं तदनन्तरं हयवरट् सूत्रे रेफः वर्तते किल, अयं रेफः पूर्वत्र वा उपदेष्टव्यः परत्र वा इति पाठ्यांशे विविच्यते। तत्र किमुक्तम्, अथवा पुनरस्तु परोपदेशः, भाष्यकारैः अन्ते किमुक्तम्, अथवा पुनरस्तु परोपदेशः। हयवरट् इति रेफः परत्रैव भवतु, हरयवट् इति मास्तु इति एते मुख्यतया अस्मिन् पाठ्यांशे विविच्यन्ते। माहेश्वर सूत्राणि 14 वर्तन्ते। तेषु सूत्रेषु ऐवन् रलिक् इति वर्णानाम् उपदेशः कृतः। किमर्थः वर्णोपदेशः? वृत्तिसमवायार्थः वर्णोपदेशः। स्मर्यते किल, वृत्तिसमवायार्थः। वृत्तिः नाम किं? शास्त्रप्रवृत्तिः। समवायः नाम वर्णानाम् आनुपूर्वी, नाम शास्त्रप्रवृत्त्यर्थम् आनुपूर्व्येण एतेषां वर्णानां सन्निवेशः कृतः। किमर्थं? प्रत्याहार संपादनद्वारा शास्त्रप्रवृत्तिः वर्णोपदेशस्य परमं प्रयोजनम् इति किल पूर्वमुक्तम्। तत्र प्रत्याहाराः कथं निष्पाद्यन्ते? अनुबन्धैः, आदिरञ्चेन सहेत इति। अनुबन्धाः 14 सूत्राणि यानि वर्तन्ते तेषु अन्तिमाः वर्णाः प्रत्याहार संपादनाय परमेश्वरेण उपदिष्टाः पाणिनये। अतः अनुबन्धानां सादित्वम्, अन्ये ये वर्णाः वर्तन्ते ते तेषाम् अनादित्वम् इति प्रसिद्धिः वर्तते। अत्र सूत्रेषु ऐवुन् इत्यादिषु माहेश्वर सूत्रेषु सर्वे वर्णाः आयीवु सर्वे वर्णाः एकवारम् उपदिष्टाः। परन्तु पश्यन्तु, हयवरट् तत्रापि हकारः वर्तते, हल् तत्रापि हकारः वर्तते, नाम हकारः द्विवारम् उपदिष्टः। अस्य प्रयोजनं किम्? हयवरट् इति सूत्रे भवतु अथवा हल् सूत्रे वा भवतु,
द्विवारं किमर्थम् उपदेष्टव्यम् इति प्रश्नः जायते, आकांक्षा जायते, तस्य समाधानम् उच्यते। हकारः यदि परत्र स्यात् नाम हल् सूत्रे एव वर्तते, हयवरट् सूत्रे हकारः नास्ति, केवलं यवरट् इति चिन्तयामः, तर्हि लाघवं वर्तते, यवरट् हल् लाघवं वर्तते, नाम परत्रैव हकारः उपदिष्टः। तर्हि को वा दोषः इत्युक्तौ अट् हश् ग्रहणेषु अट् नाम अट् गृह्यते यस्मिन् तत्, हश् गृह्यते यस्मिन् तत्, अर्थात् को वा अर्थः? अट् घटित सूत्रेषु हश् घटित सूत्रेषु हग्रहणं कर्तव्यम्, नाम हकार ग्रहणं कर्तव्यम्। कुतः? इदानीं हकारः परत्र उपदिष्टः, पूर्वत्र नास्ति। यदि पूर्वत्र नास्ति तर्हि अट् प्रत्याहारे हकारस्य स्थानं नास्ति, नाम अट्त्वेन हकारस्य ग्रहणं नास्ति। तर्हि अट्प्रयुक्त कार्यं यत् वर्तते, नाम तदंतर्गत हकार प्रयुक्त कार्यं यद् वर्तते तत् कार्यं न प्राप्नुयात्, अयं दोषः। एवमेव हश् इदानीं परत्रैव वर्तते, पूर्वत्र नास्ति, तर्हि हश् इति प्रत्याहारः कथम्? हयवरट् हकारः नास्ति इत्युक्तौ हशि च इत्यस्य स्थाने यशि च इति न्यासः क्रियते। हकारः नास्ति किल, अतएव यशि च यश्। इदानीं हकारः कुत्र वर्तते? परत्र वर्तते, पूर्वत्र नास्ति। तर्हि हकारस्य यश् प्रत्याहार अनन्तर्गतत्वेन हकार प्रयुक्तानि यानि कार्याणि वर्तन्ते तानि कार्याणि न भवेयुः। अतः हकार ग्रहणं कर्तव्यं। कुत्र? अड्घटित सूत्रे यश् घटित सूत्रे हकार प्रयुक्त कार्य संपादनाय हकार ग्रहणं कर्तव्यम् इति। कुत्र कथम् इति उदाहरणम् अपेक्षते किल, पश्यामः। हकारः इदानीं परत्रैव अस्ति, पूर्वत्र नास्ति, तर्हि कुत्र दोषः उक्तः? कुत्र हकार ग्रहणं कर्तव्यम् इत्युक्तम्? अट् घटित सूत्रेषु तत्कार्य संपादनाय। कुत्र? आतोटि नित्यम् इति सूत्रम्। आतः अटि नित्यम्, को वार्थः? अटि परतः रोः पूर्वस्य, अटि परतः रोः पूर्वस्य आतः कः भवति? अनुनासिकः नित्यं विधीयते, अनुनासिकः नित्यं भवति। को वार्थः? अटि परतः अटि परे रोः पूर्वस्य आकारस्य आतः स्थाने आतोटि आतः स्थाने कः विधीयते? अनुनासिकः विधीयते। इदमेकं सूत्रम्। अन्यत् सूत्रमस्ति दीर्घादटि समानपादे इति। दीर्घात् अटि समानपादे इति। दीर्घात् पञ्चम्यन्तं पदम्। दीर्घात् परस्य नकारस्य ऋत्वं विधीयते, रुः स्यात्। कदा? अटिपरे। यदि नकारः अच्च तयोः एकपादस्थत्वं स्यात्, नाटौ, नाटौ नाम न निषेधः, न नाटौ नकारः, नाटौ यदि
ఏకపాదస్థౌ ఇది దీర్ఘాదటి సమానపాదే ఇత్యర్థః. తస్య సూత్రస్య అర్థः. ఉదాహరణం ఏకం పశ్యామः. మహాన్ హి సహ ఇతి. మహాన్ హి సహ ఏకపాదం. మహాన్ తత్ర కిం వర్తతే? దీర్ఘాదటి కిల సూత్రం. దీర్ఘాత్ పరస్య మహాన్ దీర్ఘః వర్తతే. దీర్ఘాత్ పరస్య నకారస్య నకారः వర్తతే మహాన్. తస్య అటిపరే హి. ఇదాनीं హకారः అట్ ఇతి చింతయామः. ప్రక్రియాం పశ్యామः. ప్రథమతः అటిపరే నకారస్య కः భవతి? రుత్వం భవతి. మహార్ హి సహ. అనంతరం ఆతోటి నిత్యం. ఆతః అటి నిత్యం. అటి పరతః రోః పూర్వస్య ఆతః అనునాసికः భవతి. నిత్యం రోః అటి పరతః. ఇదాनीं హకారः అట్ ఇతి చింతయామः. అనునాసికే మహార్ అనునాసికः. మహార్ హి సహ. తదనంతరం భో భగో అఘో అపూర్వస్య యోషి. రేఫస్య యత్వం హలి సర్వేషాం యకారస్య లోపః. లోపే మహా హి సహ ఇతి రూపం సాధనీయం. ఇదాनीं దీర్ఘాదటి అటిపరే నకారస్య రుత్వం. ఇదాनीं यदि हकारः परत्रैव स्यात् तर्हि अट् प्रत्याहार अनन्तर्गतः. अतः नकारस्य ऋत्वं न सिद्ध्येत्. एवमेव आतोटि नित्यं हकारस्य अट्त्वं नास्ति. यदि अट्त्वं नास्ति तर्हि अनुनासिकः न सिद्ध्येत्. अतः अत्र हकारग्रहणं कर्तव्यम् इति. एवमेव हकारे च इति वक्तव्यं. हकारग्रहणं कर्तव्यं नाम अटि परे इति वर्तते किल. हकारे च हकारे परे ऋत्वं भवति. हकारे परे रोः पूर्वस्य आकारस्य अनुनासिकः भवति इति एवं वक्तव्यम्. एवमेव षष्ठ्योटि अत्रापि अट् अस्ति. को वार्थः? पदान्तात् झयः परस्य शस्य छः वा स्यात्. कस्मिन् परे? अटि परे. इदानीं यदि हकारः अट् प्रत्याहार अनन्तर्गतः नाम पूर्वत्र तस्य उपदेशः न स्यात् तर्हि तत्र छत्वं न सिद्ध्येत्. परन्तु भाष्ये एतस्य उदाहरणं नैव प्रदर्शितम्. यदि हकार पर शकारः स्यात् तर्हि तत् उदाहरणं भवितुमर्हति. केवलम् अनुकरणस्थलं यत्किमपि वर्तते चेत् तादृशम् उदाहरणं भवितुमर्हति. हकारस्य यदि परत्रैव उपदेशः स्यात् न केवलम् अट् सूत्रे अट् विशिष्ट अट् प्रत्याहार घटित सूत्रे किन्तु हश् यत्र हश् घटित सूत्राणि वर्तन्ते तत्प्रयुक्त कार्यं न भवेत्. किं तत्? हसि च. इदानीं हकारः पूर्वत्र नास्ति तर्हि किम् उदाहरणं? देवो हसति, पुरुषो हसति. देवो हसति, देवः देवर् ससजुषोरुः. इदानीं हसि च इति उत्वं कार्यं. यदि हकारः परत्रैव स्यात् हश् प्रत्याहार अनन्तर्गतः तर्हि हश् परत्वाभावेन रोः उत्वं न भवेत्. यदि उत्वं न स्यात् तर्हि तत्र देवो हसति इत्यादिकं न सिद्ध्येत्. अतः किं वक्तव्यं? तत्र हकारे च इति वक्तव्यं. यथा अट् प्रत्याहार घटित सूत्रे
एवं हस् प्रत्याहार घटित सूत्रेपि हकारे च इति तत्र वक्तव्यम्। भाष्ये किमुक्तं हकारे च इति अस्ति। चग्रहणं कृतं, चकारः अनुक्त समुच्चयार्थः, यत् नोक्तं तदपि संभावनीयं प्रयोजनत्वेन अथवा तत्रापि हकार ग्रहणं कर्तव्यम् इत्यर्थः। एकम् उदाहरणं विभाषेटः, विभाषा इटः को वार्थः? इनः परस्य, इटः नाम इनः परः यः इट्, ततः परेषां शीध्वं शीध्वं लुङ्लिटां धकारस्य विकल्पेन मूर्धन्यादेशः। इनः परः, इन् नाम प्रत्याहारः, इनः परः यः इट्, इन् नाम परणकारेण इट्, ततः परेषां शीध्वं लुङ्लिटां यः धकारः वर्तते तस्य धकारस्य मूर्धन्यादेशः नाम ढत्वं विकल्पेन भवति। किमुदाहरणं? लिह् धातोः लिलिहिध्वे लिलिहिड्वे त आतां झ थास् आथां ध्वम्, मध्यमपुरुष बहुवचनं, लिलिह् द्वे एवं वर्तते। इदानीं इनः परः यः इट्, लिलिह् इद्वे, आर्धधातुकस्येड्वलादेः इडागमः कृतः, लिलिह् इद्वे। हकारः पूर्वत्र नास्ति, यदि नास्ति इन् प्रत्याहार अनन्तर्गतः, तर्हि मूर्धन्यादि विभाषेटः इति सूत्रेण विकल्पेन ढत्वं न प्राप्नुयात्। अतः तत्रापि हकारग्रहणं हकारे च, हकारात्, इनः परः किल, हकारात् परः यः इट् इति एवं वक्तव्यं। हकारग्रहणं कर्तव्यम्। एवमेव भो भगो अघो अपूर्वस्य योषि, भो भगो अघो अपूर्वस्य यः, अनेन सूत्रेण अशिपरे किं विधीयते? रोः यत्वं विधीयते। देवाः सन्ति, अत्र यदि हकारः हयवरट् सूत्रे न स्यात् तर्हि भो भगो इति सूत्रस्य प्रवृत्तिः न स्यात्। अतः एतादृशस्थलेष्वपि यत्र यत्र हग्रहणं कर्तव्यं, यत्र यत्र लक्ष्यानि उपलभ्यन्ते तत्र सर्वत्रापि हग्रहणं कर्तव्यम् इति हकारे च इति चकारेण अयमर्थः लभ्यते। एतावत्पर्यन्तं किमुक्तं? हकारः परत्र यदि उपदिश्येत इत्युक्तं, हकारग्रहणं कर्तव्यम् इत्युक्तम्। इदानीं परत्र मास्तु, हकारग्रहणं पूर्वत्रैव भवतु, पूर्वत्रैव हकारस्य उपदेशः भवतु, हयवरट् तत्रैव भवतु। यदि हल् सूत्रे हकारग्रहणं न स्यात् तर्हि कुत्र दोषः भवति? कित्व स इट्, कित्व सेड्विधयः झल् ग्रहणानि च इति वार्तिकम्। कित्वत् सेड्विधयः झल् ग्रहणानि च को वार्थः? अत्र शेषपूर्णं किमपि नास्ति, अर्थात् कित्वत् सेड्विधयः झल् ग्रहणानि च हकारं प्रयोजयन्ति इत्यर्थः। नाम तद्घटितानि यानि झल् घटितानि यानि सूत्राणि वर्तन्ते, अथवा कित्व विधायकं, कित्व विधिः, सविधिः, यड्विधिः, तत्रापि हकारग्रहणं कर्तव्यम् इति।
चत्वारि उक्तानि। कित्वं सविधिः यड्विधिः एवमेव झल् घटित सूत्र प्रयुक्तं कार्यं सूत्रेण विधीयमानं कार्यम् एतेषु हग्रहणं कर्तव्यम् इति। तत्र प्रथमं किं भवति? कित्वविधिः। कित्वविधौ हग्रहणं कर्तव्यं। कुत्र? सूत्रं रलो व्युपधाद्धलादेः संश्च इति। रलः व्युपधात् हलादेः संश्च इति। व्युपधः व्युपधः रलो व्युपधात् वि उपध उश्च इश्च वि नाम उकारोपधः एवमेव इकारोपधः। व्युपधः हलादिः यः रलन्तः ततः परौ क्त्वासनौ विकल्पेन कित्वं प्राप्नुतः। अर्थात किं किम् अपेक्षते? इकारोपधत्वम् अथवा उकारोपधत्वम्, हलादित्वम्, रलन्तत्वम्। ततः परस्य त्वा प्रत्ययस्य वा सन् प्रत्ययस्य वा विकल्पेन कित्वं विधीयते। किम् उदाहरणम्? एकम् उदाहरणं दिद्योतिषते दिद्युतिषते द्युतधातुः सन्नन्तः दिद्योतिषते सनः कित्वविकल्पेन यदि कित्वं वर्तते तर्हि किम् इति च गुणनिषेधः। दिद्युतिषते दिद्योतिषते कित्वाभावपक्षे। इदानीं स्नेहधातुं स्वीकुर्मः। तत्रापि रूपद्वयम् अपेक्ष्यते। स्नेहित्वा स्निहित्वा सिस्निहिषति सिस्नेहिषति। एकं त्वा प्रत्ययस्य उदाहरणम्, अपरं सन् प्रत्ययस्य उदाहरणम्। इदानीं पूर्वत्रैव उपदेशः, परत्र उपदेशः नास्ति, परत्र हकारः नास्ति। तर्हि रल् प्रत्याहारे हकारस्य अभावेन रलन्तत्वाभावेन अत्र कित्वं विकल्पेन न सिद्ध्येत्। नाम कित्वं न स्यात्, सनः कित्वं वैकल्पिकेन न भवेत्। तर्हि रूपद्वयं न सिद्ध्येत्। स्निहित्वा सर्वदा स्निहित्वा स्नेहित्वा इति रूपद्वयम्, अथवा सिस्निहिषति सिस्नेहिषति इति रूपद्वयं न सिद्ध्येत्। तदर्थं किं वक्तव्यं? हकाराच्च। कुत्र? रलो व्युपधाद्धलादेः संश्च इति सूत्रे हकाराच्च हकारग्रहणं तत्रापि कर्तव्यम्। द्वितीय स्लाइड 10। यथा कित्वविधौ हकारग्रहणं कर्तव्यं सविधावपि हकारग्रहणं कर्तव्यम्। कुत्र? शल इगुपधादनिटः सः इति सूत्रम्। शलः इगुपधात् अनिटः सः इति। इदानीम् अनेन सूत्रेण किं विधीयते? च्लेः सादेशः विधीयते। तस्य को अर्थः? इगुपधः यः शलन्तः ततः परस्य अनिटः च्लेः सादेशः भवति। प्रक्रियां पश्यामः। अभुक्षत् अधुक्षत् इति। अधुक्षत् कथं? तत्र दुह् धातुः, दुह् धातोः लुङ् प्रथमपुरुष एकवचनं, चिल् प्रत्ययः अदुः त। इदानीं पूर्वत्र परत्रापि अस्ति इति चिन्तयामः। एवञ्च यदि परत्रापि अस्ति तर्हि किं भवति? इदुपदः भवति, उदुपदः भवति, एवमेव शलन्तः अपि भवति। तदानीं च्लेः सादेशः अदुः सा त
एवं स्थिते हकारस्य घत्वं केन सूत्रेण दादेर्धातोर्घः हकारस्य घकारः अदुघ सा त दकारस्य भष्भावः अनन्तरं घकारस्य चर्त्वं सकारस्य शत्वं कषयोः योगे षकारः अधुक्षत इति। इदानीं यदि परत्र हकारः न स्यात् तर्हि दुः शेषसर् हल् परत्र हकारः नास्ति उदुपधत्वेपि शलन्तत्वाभावेन अत्र सादेशो न स्यात्। अतः सविधौ किं वक्तव्यं हकारग्रहणं तत्रापि कर्तव्यं। तृतीयं प्रयोजनं इड्विधावपि हकारग्रहणं कर्तव्यं। कुत्र रुदिः स्वपिः रुदादिभ्यः सार्वधातुके इति सूत्रं। रुदादिभ्यः परस्य वलादेः सार्वधातुकस्य किं भवति इडागमः विधीयते इडागमः प्रवर्तते विधीयते। रुदिः रोदिति इत्युदाहरणम्। रुदादिभ्यः परस्य वलादेः सार्वधातुकस्य इडागमः अनेन सूत्रेण विधीयते। अत्र वलादिलक्षण इड्विधि संपादनाय रुदादिभ्यः सार्वधातुके इति सूत्रे किं वक्तव्यं हकारस्य च हकारस्य इति वक्तव्यम्। अर्थात् तत्र हकारग्रहणं कर्तव्यम्। कुत्र रुदिः हृदधातोः लोट् मध्यमपुरुष एकवचनं सेर्ह्यपिच्य सेः हि आदेशः हृद् हि एवं वर्तते। इदानीं वलादेः आर्धधातुकस्य परत्र यदि न स्यात् तर्हि तस्य वल्त्वं नास्ति। यदि वल्त्वं नास्ति तर्हि इडागमः न स्यात्। अतः इड्विधावपि किं वक्तव्यं हकारग्रहणं कर्तव्यम् इति इदमेकं प्रयोजनम्। अन्यत् प्रयोजनं किमुक्तं झल् ग्रहणेषु इति। झल् ग्रहणानि इति किल कित्वक्सेड्विधयः झल् ग्रहणानि हकारं प्रयोजयन्ति इति। झल् ग्रहणानि नाम झल् ग्रहणेषु झल् यस्मिन् वर्तते तद्घटितसूत्रेषु हग्रहणं कर्तव्यं। कुतः तत्प्रयुक्तकार्यसम्पादनाय इति। कुत्र झलो झलि को वार्थः झलः परस्य सस्य लोपः विधीयते कस्मिन् परे झलि परे। झलः परस्य सस्य लोपः भवति झलि परे। उदाहरणं किम् अदाग्धाम् इति। अदाग्धाम् कथं दह धातुः दह धातोः लङ् प्रथमपुरुष द्विवचनम् अडागमः तस्प्रत्ययः तस्थस्थमिपान्तान्तं तामः तसः तामादेशः अदः ताम् चिलिप्रत्ययः सिजादेशः। तत्र अदः स ताम् एवं वर्तते। ततः वदव्रज हलन्तस्याचः हलन्तः भवति अतः वृद्धिः अदाः स ताम्। तदनन्तरं हकारस्य घत्वं दादेर्धातोर्घः हकारस्य घत्वे अदाघ स ताम् एवं स्थिते सलोपे कर्तव्ये नाम हकारः पूर्वत्र अस्ति परत्र अस्ति इति धिया समन्वयः क्रियते। अदाघ स ताम् इति स्थिते सलोपे कर्तव्ये सलोपः केन सूत्रेण
झलोझलि झलोझलि इति सूत्रेण सलोपे कर्तव्ये घत्वस्य असिद्धत्वात् हकारस्य झल्त्वम् आश्रित्य सकारस्य लोपः सकारस्य लोपे अदाघृताम् अनन्तरं धत्वं धत्वादि कार्याणि अदाग्धाम् इति रूपं सिद्ध्यति परन्तु अत्र यदि पूर्वोपदेशः पूर्वत्रैव स्यात् परत्र न स्यात् तर्हि हकारः झल् प्रत्याहार घटितः न भवति यदि झल् प्रत्याहार घटितः न स्यात् तर्हि झलोझलि झलः परत्वाभावेन हकारस्य सकारस्य लोपः न स्यात् अतः तत्रापि हग्रहणं कर्तव्यम् इति एवं रीत्या किम् उक्तं पूर्वोपदेशे अट् अश् ग्रहणेषु हग्रहणं कर्तव्यम् इत्युक्तं यदि परोपदेशः तत्र पूर्वोपदेशः परोपदेशः तत्र यदि पूर्वोपदेशः तस्य प्रयोजनं किम् अट् प्रयुक्त कार्य संपादनं हश् प्रयुक्त कार्य संपादनं प्रयोजनं यदि परोपदेशः कित्वादि प्रयुक्त कार्य संपादनं यदि केवलं परत्रैव उपदिश्येत तर्हि हग्रहणं कर्तव्यं यदि पूर्वत्रैव उपदिश्येत तदानीमपि हग्रहणं कर्तव्यं यदि पूर्वत्रापि वर्तते परत्रापि वर्तते तदानीं पूर्वोपदेशस्य अट् अश् एतत् प्रयुक्त कार्य संपादनं प्रयोजनं भवति परत्र उपदेशादेव कित्वादि कार्य संपादनं प्रयोजनं भवति अतः पूर्वत्रापि उपदेशः अपेक्ष्यते परत्रापि उपदेशः अपेक्ष्यते तत्र भाष्यकारैः किमुक्तं यदि किञ्चित् अन्यत्रापि उपदेशे प्रयोजनमस्ति तत्रापि उपदेशः कर्तव्यः इति केवलं किमुक्तम् अट् हश् पूर्वोपदेशस्य अट् हश् प्रयोजनद्वयं परोपदेशस्य कित्वादिकं कित्व स इट् झलोझलि एतानि प्रयोजनानि उक्तानि यदि अन्यत्रापि प्रयोजनं स्यात् तत्रापि उपदेशः कर्तव्यः इति एवञ्च हकारस्य पूर्वत्रापि उपदेशः अपेक्ष्यते परत्रापि हयवरट् हल् इति सूत्रद्वये च हकारस्य उपदेशः आवश्यकः अयमन्यः अंशः हकारस्य द्विरूपदेशः इति अंशः समाप्तः अयमन्यः अंशः हयवरट् इति सूत्रे रेफः वर्तते स च रेफः हरयवट् इति पूर्वत्र वा परत्र वा इति संशयः प्रश्नः नाम संभावनया हरयवट् इति भवतु हयवरट् इति न्यासो वा भवतु कश्चात्र विशेषः किं वैलक्षण्यम् इति प्रश्नः तत्र यदि परोपदेशः नाम परत्र कुत्र हयवरट् नाम यथा न्यासः यदि परोपदेशः स्यात् तर्हि अनुनासिक द्विर्वचन परसवर्णानां प्रतिषेधः वक्तव्यः अनुनासिकः प्राप्नोति द्विर्वचनं प्राप्नोति एवं परसवर्णः प्राप्नोति अनुस्वारस्य तेषां प्रतिषेधः वक्तव्यः एरोनुनासिके अनुनासिको वा इति अनुनासिकः अचोरहाभ्यां द्वे द्वित्वम् अनुस्वारस्य ययि परसवर्णः इति परसवर्णः तस्मिन् पक्षे परोपदेश पक्षे हयवरट् इति न्यासे
त्रयः प्रसज्यन्ते अतिव्याप्तिः स च वारणीयः। अनुनासिकस्य निषेधः वक्तव्यः, एवं द्वित्वस्य निषेधः वक्तव्यः, तथा परसवर्णस्य निषेधः वक्तव्यः। कुत्र कुत्र सोदाहरणं प्रदर्शयामि। यदि रेफः परत्र स्यात् नाम हयवरट् तत्र स्यात् तर्हि यरोनुनासिके नुनासिको वा इति। को वार्थः? यरः पदान्तस्य अनुनासिके परे अनुनासिकः विकल्पेन भवति। पदान्तस्य यरः अनुनासिके यमगणनानां नासिका च अनुनासिकवर्णाः, अनुनासिके परे अनुनासिकः विकल्पेन भवति इति। इदानीं यदि परत्र स्यात् तर्हि स्वर्नयति, प्रातर्नयति, स्वर्नयति तत्र पदं भवति। स्वर् इति यद्यपि अव्ययं भवति, अव्ययेभ्यः अपि विभक्त्युत्पत्तिः प्रथमैकवचनम् उत्पद्यते। अव्ययादाप्सुपः तस्य लुग् भवति, तेषामपि पदत्वमस्ति। एवञ्च स्वर् इति पदं भवति, पदान्ते यर् अस्ति। कुतः? हयवरट् परत्र रेफः वर्तते, नाम रेफः यर् प्रत्याहारान्तर्गतः। यदि यर् प्रत्याहारान्तर्गतः तदानीं तस्य नयति नकारः अनुनासिकः परत्वेन वर्तते, तर्हि रेफस्य अनुनासिकः प्राप्नुयात्। रेफस्य अनुनासिकः कः भवति? तुल्यस्थानकः भवति। ऋटुरशानां मूर्ध रेफः मूर्धस्थानकः, मूर्धस्थानकः अनुनासिकः अणकारः वर्तते, अतः रेफस्य स्थाने अणकारः प्राप्नुयात्। तद्वारणाय किं वक्तव्यम्? अनुनासिक प्रतिषेधः वक्तव्यः। हयवरट् इति परत्रोपदेशे स्वर्णयति इत्यादौ रेफस्य अणत्ववारणाय अनुनासिकवारणाय प्रतिषेधः वक्तव्यः। एवं परोपदेशे द्वित्वस्यापि प्रतिषेधः वक्तव्यः। कुत्र? अचोरहाभ्यां द्वे। को अर्थः? अचः पराभ्यां रेफ हकाराभ्यां परस्य यरः द्वित्वं विकल्पेन विधीयते। अचः पराभ्यां रेफ हकाराभ्यां परस्य यरः द्वित्वं विकल्पेन भवति। कुत्र? एकम् उदाहरणं। मद्रह्रदः भद्रह्रदः। मद्रह्रदः अत्र मद्र अचः पराभ्यां रेफ हकाराभ्यां परस्य अचः परा रेफ अचो रहाभ्यां यरः द्वित्वं भवति इति। अचः पराभ्यां रेफ हकाराभ्यां परस्य ह्रद मद्र ह्रद। मद्र इत्यत्र हकारः अस्ति किल, मद्र अकारः अस्ति। ततः परः हकारः, ततः परः रेफः यर् वर्तते। तस्य रेफस्य किं प्राप्नोति? द्वित्वं प्राप्नोति। अयं दोषः। रेफस्य द्वित्वन्न इति द्वित्वप्रतिषेधः वक्तव्यः। कस्मिन् पक्षे? परोपदेशपक्षे। परोपदेशपक्षे यथा तत्र अनुनासिकप्रतिषेधः एवमेव द्वित्वस्यापि प्रतिषेधः वक्तव्यः। एवं परोपदेशे अन्यः दोषोऽपि वर्तते। कः? परसवर्णः प्राप्नोति। केन सूत्रेण परसवर्णः विधीयते? अनुस्वारस्य ययि परसवर्णः। अनुस्वारस्य ययि परे परसवर्णः भवति इति। भवतु को वात्र दोषः इत्युक्तौ कुण्डं रथेन एकम् उदाहरणं पश्यामः। कुण्डं रथेन, कुण्डम् अनुस्वारः वर्तते,
अनुस्वारस्य यय् परत्वेन वर्तते। यय् किमस्ति? रथेन रेफः वर्तते। रेफः वर्तते, तदानीम् अनुस्वारस्य परसवर्णः प्राप्नोति। परसवर्णः अनुस्वारस्य स्थाने रेफः प्राप्नोति। पुनरेकवारं पश्यन्तु। कुण्डं रथेन, कुण्डम् अनुस्वारः वर्तते, तस्य यय् परत्वेन वर्तते। यय् परे अनुस्वारस्य परसवर्णः विधीयते। रेफसदृशः पुनः रेफः कस्य स्थाने? अनुस्वारस्य स्थाने। अनुस्वारस्य स्थाने परसवर्णेन पुनः रेफः प्राप्नोति। तस्य निषेधः वक्तव्यः, नाम परसवर्णस्य निषेधः वक्तव्यः। एवं रीत्या रेफस्य परोपदेशे अनुनासिकप्रतिषेधः वक्तव्यः, द्वित्वप्रतिषेधः वक्तव्यः, एवं परसवर्णप्रतिषेधश्च वक्तव्यः इत्युक्तम्। यदि पूर्वोपदेशः नाम हरयवट्, तर्हि कित्वप्रतिषेधः वक्तव्यः। कुत्र? रलो व्युपधात् हलादेः संश्च, रलः व्युपधात् हलादेः संश्च। अनेन सूत्रेण किं विधीयते? त्वासनोः रलन्तात् परक् त्वासनोः कित्वं विधीयते। तत्र विकल्पेन देवित्वा। इदानीं दिवधातुं स्वीकुर्मः। यदि हरयवट् इत्युच्यते तर्हि रल् प्रत्याहारे वकारोऽपि आपतते। तर्हि वकारस्य रल्त्वेन दिव इति रलन्तत्वात् ततः परस्य क्त्वा इत्यस्य सनः वा विकल्पेन कित्वं स्यात्। तर्हि पक्षे किङिति च इति गुणनिषेधः स्यात्। देवित्वा इत्यत्र दिवित्वा इति अनिष्टं रूपं स्यात्। दिदेविशति इत्यस्य स्थाने दिदिविशति इत्यपि अनिष्टं रूपं स्यात्। अतः तद्वारणाय पूर्वोपदेशपक्षे कित्वस्य प्रतिषेधो वक्तव्यः। तत्र कित्वस्य प्रतिषेधो वक्तव्यः इत्युक्तं किल, तद्वारयति कश्चन। कथं? रलो व्युपधात् इति सूत्रम् अस्ति किल। रलः व्युपधादित्यत्र छेदः अन्यथा क्रियते। रलः अव व्युपधात् इति। अव नाम वकारान्त भिन्नात्, अवकारान्तात् इत्यर्थः। नाम वकारान्त भिन्नात् रलन्तात् परस्य त्वा प्रत्ययस्य कित्वम्। यदि वकारान्तः भवति तर्हि त्वा प्रत्ययस्य सन् प्रत्ययस्य वा कित्वं तत्र नास्ति। दिवधातुः वकारान्तः, अतः अत्र कित्वप्रसक्तिः नास्ति। एवञ्च पूर्वोपदेशपक्षे कित्वस्य प्रतिषेधो वक्तव्यः इति यः दोषः दत्तः स च दोषः परिहृतः। यदि पूर्वोपदेशः तदानीं व्योश्च लोपो वक्तव्यः इति अन्यः दोषः दत्तः। व्योश्च लोपः वक्तव्यः इति। कुत्र? गौधेरः। गौधेरः गोधायाः ढक्, गोधा शब्दात् ढक् प्रत्ययः ढकारस्य येयादेशः, आकारस्य लोपः। गो आदिवृद्धिः गौधेय र एवं वक्तव्यं। गौधेय र एवं स्थिते तत्र लोपो व्योर्वलि इति सूत्रेण यकारस्य लोपः कर्तव्यः। यकारस्य लोपे गौधेरः इति रूपं भवति। परन्तु यदि रेफः पूर्वत्रैव स्यात् तर्हि लोपो व्योर्वलि वल् प्रत्याहारान्तर्गतः रेफः न भवति। यदि वल् प्रत्याहारान्तर्गतः रेफः न भवति तर्हि लोपो व्योर्वलि इति लोपः न सिद्ध्येत्। अतः व्योश्च लोपो वक्तव्यः। एवमेव पचेरन्
यकारस्य तत्रापि लोपो वक्तव्यः। जीरदानुः जीवधातोः जीवेरदानुः रदानु प्रत्ययः तत्रापि लोपो व्योर्वलि वकारस्य लोपः वक्तव्यः। वल् प्रत्याहारान्तर्गतः नास्ति। अयं दोषः परिह्रियते। कथं? लोपो योर्वलि इत्यत्र लोपः व्योः वलि इति छेदः इति चिन्तयामः, परन्तु तत्र र्वलि इति छेदः क्रियते। न केवलं वलि परे किन्तु रेफेपि परे। अतः जेरदानुः पचेरन् इत्यादिषु स्थलेषु तत्र रेफे परे गौधेरः गौधेयिर रेफे परेपि लोपो व्योर्वलि अर्वलि इति छेदेन विभागेन रेफस्य लोपः सिद्ध्यति। अतः व्योश्च लोप कथन आवश्यकता नास्ति। अयं दोषः परिहृतः। भाष्यकाराः वदन्ति अथवा पुनरस्तु परोपदेशः। अथवा पुनरस्तु परोपदेशः नाम हयवरट् इति न्यास एव भवतु। यदि हयवरट् इति न्यासः स्यात् तर्हि दोषत्रयमस्ति किल? अनुनासिक द्विर्वचन परसवर्ण तेषां प्रतिषेधः वक्तव्यः किल? अनुनासिक द्विर्वचन एवं परसवर्ण। इदानीं प्रथम तृतीय दोषयोः परिहारः उच्यते। कथं? रेफोष्मनां सवर्णाः न सन्ति। रेफस्य रेफोष्मनां सवर्णाः न सन्ति। स्वर्णयति स्वर्णयति तत्र किमुक्तं? रेफस्य नकारः प्राप्नोति इत्युक्तं, परन्तु तत्र तस्य सवर्णः नास्ति। अतः अनुनासिकापत्तिः नास्ति। एवं कुण्डं रथेन इत्यत्रापि अन्तरतमः रेफस्य अन्तरतमः परसवर्णोऽपि नास्ति। एवं रीत्या प्रथमदोषः परिहृतः, नाम अनुनासिक प्रतिषेधो वक्तव्यः एवं परसवर्ण प्रतिषेधो वक्तव्यः इति दोषद्वयं वारितम्। इदानीं दोषत्रये द्वितीयः दोषः अवशिष्टः। कः दोषः? मद्रहृदः भद्रहृदः इत्यत्र अचोरहाभ्यां द्वे इति द्वित्वं प्राप्नोति इति। स च दोषः वार्यते। कथं? नेमौ रहौ कार्यिणौ इति निमित्ताविमौ इति भाष्यकाराणां वचनं। नेमौ रहौ कार्यिणौ कुतः? अचोरहाभ्यां द्वे रहाभ्यां परस्य इति। नाम प्रत्यक्षतः रेफस्य हकारस्य च निमित्तत्वं दृश्यते। प्रत्यक्ष सिद्धं निमित्तत्वं रेफहकारयोः। कार्यत्वं तावत् अनुमीयते। प्रत्यक्ष सिद्धेन यत् अनुमीयते तस्य बाधः। एवञ्च रेफस्य हकारस्य वा निमित्तत्वमेव तस्य कार्यत्वं नास्ति। नेमौ रहौ कार्यिणौ द्विर्वचनस्य किं तर्हि निमित्ताविमौ इति। तत्र कश्चन न्यायः प्रदर्शितः। सर्वे ब्राह्मणाः भोज्यन्ताम् माठर कौण्डिन्यौ परिवेविशाताम् इति। सर्वे ब्राह्मणाः भोज्यन्ताम् माठर कौण्डिन्यौ अपि ब्राह्मणौ यद्यपि तथापि तत्र परिवेशनं साक्षात् विधीयते। अतः परिवेशनस्य विधानेन तत्काले तयोः भोजनं नास्ति। तथा प्रकृतेपि अनन्तरं भवतु नाम स च अन्यः विषयः। अत्र प्रत्यक्ष सिद्धेन अनुमितस्य बाधः वर्तते। एवमेव प्रकृतेपि रेफहकारयोः निमित्तत्वमेव न तु कार्यत्वम्। एवञ्च हयवरट् इति परोपदेशः अथवा पुनरस्तु परोपदेशः इति पक्षः युक्तः।